तथ नो कुतः संशयः न संशयः। श्रीसुखविगुरौ उवाच एतया भीतक्रमसुता प्राचीन परिसत्य रुद्रगीतेन हरिसिद्धिमापुतस्य काम्। ओंकार कृष्ण कनकवर्णविभूषणेन भ्रातकपोलपतनो दुरसत्कैः च अष्टायुधैरनुचरे मुनिभिः सुरेन्द्रैराशेवितो गरुडकिन्नरगीतकीर्तिः पीनायताक्षभुजमण्डलमलक्ष्यमध्यदक्षिणास्पर्धप्रिया परिवृतो वनमालया च बाह्यस्मतः पुरुषया सुखान्तपन्नां पर्जन्यनादहृदया सतिनामलोक। श्रीभगवानुवाच वरं गणेश वरं गणेशं भद्रं को यूयं मे जठानन्दना सौहार्देन धर्मा तुष्टोऽहं सौहृदेन वै एतां रुद्रगीतेन सायं प्रातः समाहिता सुमन्त्यहं कामकरान्ता।